नमामि गदीक्षांगे संगे जगदीशनंदके श्रीमान नारायणो विष्णुः वासुदेवो अभिरक्षतु श्री वासुदेवो अभिरक्षतु नमः नमस्तु अनंताय सहस्रमूर्तये सहस्रपादाक्ष शिरोरुहराघवे सहस्रनाम्नि पुरुषाय चाक्षुते सहस्रकोटियुगधारिणी नमः सहस्रकोटियुगधारिणो नमः संध्यानुवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविद्यो भूतिर्ध्रुवानीति रमते मम श्रीभगवानुवाच चिन्तयन्तो मामे जनाः पर्युपासते येषां विद्यापयुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे आर्तां शिथिलाश्च भीतान् घोरेषु च व्याधिषु वर्तमानाः संकीर्तनाय समाक्रमिमुक्तदुःखाः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैवान् बुद्ध्यात्मना वां प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि सर्वं श्रीः कृष्णार्पणमस्तु। अस्यागां श्रीं देवः देवोत्तमा देवता सार्वभौमाखिलाण्डकोटि ब्रह्माण्डनायक श्रीभूनिडा समेत श्रीमन् श्री वैकुण्ठलक्ष्मी नारायण स्वामिने नमः। प्रातः भगवान् आराधनीयः चित्रहं समर्पयामि कामरं समर्पयामि नृत्यं समर्पयामि गीतहं श्रावयामि आन्दोलिकारोहणं समर्पयामि अश्वारोहणं समर्पयामि गजारोहणं समर्पयामि ध्वजारोहणं समर्पयामि सर्वोपचारा नित्योपचारा षोडशोपचारा नित्याः उपचारं विधानेन सुप्रीतः सुप्रसन्नः वरदा भवन्तु। देवदेवा जगन्नाथ भक्तवत्सलाः श्रीधराः भोज्यासनाङ्गं देवे च अङ्गीकुरु दयः भोज्यासनहस्त हरणवेणुं Dangerous school lighters that if you take them to school, your principal will make you the king of the school. But before that, if you're in college, like us, and if you're in school, like and subscribe.